त्रीणि कार्याणि अस्माभिः संस्कृतज्ञैः विशेषतया चिन्तनीयानि। यानि त्रीणि कार्याणि अग्रिमवर्षेषु संस्कृतस्य चित्रपरिवर्तनं कर्तुं शक्नुयुः। तत्र प्रथमं भवति जनानां संस्कृतपाठनम् इति। द्वितीयं भवति विद्यालयेषु महाविद्यालयेषु संस्कृतस्य पाठने परिवर्तनम् इति। तृतीयं कार्यं भवति संस्कृतविज्ञान अर्थशास्त्रादि आधुनिकविषयैः सह संस्कृतस्य सम्बन्धकल्पनं तद्विषये शोधकार्यम् इति। प्रथमः विषयः यः अस्ति सः संस्कृतप्रचारात्मकः कार्यक्रमः। लोकानां जनानां संस्कृतविषये यदि भावपरिवर्तनं करणीयं तर्हि तदर्थं कार्यक्रमः कः? इदानीं जनाः संस्कृतं कठिनम् अपि च संस्कृतस्य पुनः आनेतुम् अग्रे आनेतुं न शक्यते, अन्यभाषाः बहु दूरं गताः सन्ति, संस्कृतं बहु पृष्ठतः अस्ति, लोकभाषारूपेण तस्य पुनः सार्वत्रिकभाषारूपेण पुनः तस्य आनयनं न शक्यम्, अपि च तत्र का आवश्यकता अस्ति? अन्यभाषाः सन्त्येव, पुनः संस्कृतस्य का आवश्यकता? अनुवादाः सन्ति खलु इत्यादिरूपेण ते चिन्तयन्ति। तर्हि तस्मिन् सन्दर्भे संस्कृतं सरलम् अपि च संस्कृतं पुनः सार्वत्रिकरूपेण लोकभाषा व्यवहारभाषा भवितुम् अर्हति, साध्यम्। अपि च भारतस्य विकासाय संस्कृतम् अत्यन्तम् आवश्यकम्, अनिवार्यम् इति एतत् भावत्रयं जनमानसे उत्पादनीयम्। सरलं, साध्यम्, आवश्यकम् इति एतान् त्रीन् शब्दान् वयं सर्वे स्मरामः। सरलं, साध्यम्, आवश्यकम्। तर्हि सरलं, साध्यम्, आवश्यकम् इति अत्यावश्यकम् इति अनिवार्यम् इति शब्दप्रयोगं न करोमि अहं, यतः अनिवार्यम् इति वदति चेत् जनाः तत् पुनः एकम् एक्स्ट्रीम् अतिभावम् उत्पादयति इति कारणेन स्वीकारः न भवति। अतः अत्यावश्यकम् इति वदति चेत् अपि अस्माकं कार्यं जनाः चिन्तयन्ति चेत् पर्याप्तं कार्यं सेत्स्यति। अतः एवं सरलं, साध्यम्, अत्यावश्यकम् इति भावत्रयम् उत्पादनीयं चेत् तदर्थम् एकः एव मार्गः जनानां संस्कृतपाठनं, संस्कृतशिक्षणं। सम्भाषणं तु माध्यमं, सम्भाषणमाध्यमेन अपि च केवलं सम्भाषणमाध्यमम् इति चिन्तनमपि मास्तु, भिन्नभिन्नप्रकारेण जनानां संस्कृतपाठनं करणीयं। तत् संस्कृतपाठनम् आकर्षकं भवेत्। तत् संस्कृतपठनसमये जनानां मनसि सरलमस्ति इति भावना भवेत्। अतः तया रीत्या आकर्षकरूपेण संस्कृतस्य पाठनं करणीयं। जनाः पठितुं सज्जाः। स्थाने स्थाने, नगरे नगरे, ग्रामे ग्रामे, प्रतिनगरं भिन्नभिन्नस्थानेषु भिन्नभिन्नप्रकारस्य कक्ष्याः भवेयुः, संस्कृतकक्ष्याः। साप्ताहिककक्षा भवेत्, सप्ताहे दिनत्रयस्य कक्षा भवेत्, एकमासात्मककक्षा भवितुम् अर्हति, त्रिमासात्मककक्षा भवितुम् अर्हति, षण्मासानां कक्षा भवितुम् अर्हति। पत्राचारमाध्यमेन संस्कृतपठनस्य प्रात्यक्षिकपाठनस्य रूपेण कक्षा भवितुम् अर्हति, अथवा भाषाप्रवेश इति पुस्तक आधारेण संस्कृतपाठनं भवितुम् अर्हति, अथवा गीताशिक्षणमाध्यमरूपेण संस्कृतपाठः भवितुम् अर्हति, सरला सुगम इत्यादि पुस्तकानां माध्यमेन संस्कृतपाठः भवितुम् अर्हति। बालानां संस्कृतशिक्षणस्य, क्रीडामाध्यमेन संस्कृतशिक्षणस्य संस्कृतबालकेन्द्रम् इति कार्यक्रमः भवितुम् अर्हति, यत्र भाषया सह संस्कारः अपि बालानां भवति, अथवा सुभाषितानां माध्यमेन संस्कृतशिक्षणस्य पाठनकार्यक्रमः भवितुम् अर्हति, पञ्चतन्त्रमाध्यमेन संस्कृतशिक्षणस्य कार्यक्रमः भवितुम् अर्हति, रघुवंशमाध्यमेन संस्कृतपाठनस्य कार्यक्रमः भवितुम् अर्हति, नीतिशतकमाध्यमेन संस्कृतपाठनस्य कार्यक्रमः भवितुम् अर्हति, भगवद्गीतामाध्यमेन संस्कृतशिक्षणस्य कार्यक्रमः भवितुम् अर्हति। एवं
भिन्नभिन्नमाध्यमानां द्वारा अस्माभिः जनानां संस्कृतकक्षाः आयोजनीयाः। सार्वत्रिकरूपेण व्यापकरूपेण बहुषु स्थानेषु बहुविधाः एतादृश संस्कृतशिक्षणकार्यक्रमाः भवेयुः। यथा स्वातन्त्र्यान्दोलनसमये तत्र हिन्दीशिक्षणकार्यक्रमाः स्थाने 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 भवन्ति स्म, तद्वत् इदानीम् अस्माभिः तथा संस्कृतशिक्षणकार्यक्रमाः समाजमध्ये यदि क्रियन्ते तत्र पुनः संस्कृतशिक्षकाः, एते संस्कृतछात्राः, संस्कृतकार्यकर्तारः संस्कृतेन सरलतया व्यवहारं कुर्वन्तः भवन्ति। जनानां तं संस्कृतव्यवहारं श्रुत्वा दृष्ट्वा जनानां मनसि विचारपरिवर्तनं भवति संस्कृतविषये। सरलमस्ति, इदानीं व्यवहारे अस्ति इत्यादि इत्यादि। बालाः, महिलाः, वृद्धाः, युवानः, प्रौढाः, सर्वविधजनाः, शिक्षिताः, अशिक्षिताः, ग्रामीयाः, नागरिकाः, सर्वविधजनाः यदा संस्कृतेन व्यवहारं कुर्वन्ति, सम्भाषणं कुर्वन्ति, तदा जनानां कल्पना एतं विचारं स्वीकर्तुं शक्नोति यत् भवितुमर्हति संस्कृतभाषा पुनः व्यवहारभाषा भवितुमर्हति। आङ्ग्लभाषायां वदति किल, इट् शुड् क्याच् द इमेजिनेशन् आफ् पीपल् इति। जनानां कल्पना एतं विचारं ग्रहीतुं शक्नुयात् इति। तथा करणीयम् अस्माभिः। विपण्याम्, उपहारमन्दिरे, गृहे, विद्यालये, कार्यालये तत्र तत्र जनैः स्वच्छन्दतया व्यवह्रियमाणं संस्कृतं श्रुत्वा, दूरभाषामाध्यमेन भवेत्, सम्भाषणमाध्यमेन भवेत्, कक्षामाध्यमेन भवेत्, जनैः प्रयुज्यमानं संस्कृतं श्रुत्वा दृष्ट्वा जनमानसपरिवर्तनं भवति। आम्, संस्कृतं सरलं साध्यम् इति। अपि च यदा जनाः संस्कृतं ज्ञात्वा गीताम् अवगन्तुं शक्नुवन्ति, पुनः योगम् अवगन्तुं शक्नुवन्ति अथवा अन्यविचारान् प्राप्नुवन्ति, तदा तेषाम् अपि एतद् आवश्यकम्, एतस्य उपयोगः अस्ति, अत्यन्तम् आवश्यकम् इति भावना निर्माणं भवति। तर्हि एवं समाजम् अन्येन केनापि प्रकारेण एतद् भवितुं नार्हति। संस्कृतं सरलम् इति प्रत्यक्ष अनुभवः यदा भवति कस्यचन, तदा एव सः एतत् अङ्गीकरोति। अन्यथा अस्माकं वादानां कारणेन, भाषणानां कारणेन, तर्काणां कारणेन, लेखनानां कारणेन पूर्णविश्वासः न भवति। अतः अस्माभिः एवं यदि व्यापकरूपेण समाजमानसपरिवर्तनं करणीयं, संस्कृतानुकूलवायुमण्डलनिर्माणं करणीयं, संस्कृतानुकूलजनमानसनिर्माणं करणीयं, तर्हि तदर्थम् एकमात्रम् उपायः संस्कृतशिक्षणकार्यक्रमाः। लोकानां विद्यालयेषु महाविद्यालयेषु पाठनं तद्भिन्नं, समाजे तत्र तत्र एतादृशकार्यक्रमाः, सम्भाषणशिबिराणि, पत्रालयशिक्षणयोजनायाः प्रत्यक्षपाठः, अन्यान्यविधसंस्कृतकक्ष्याः, संस्कृतबालकेन्द्रम् इत्यादि इत्यादि। तर्हि इदानीं संस्कृतछात्राणां, संस्कृतशिक्षकाणाम् एकं मुख्यं कार्यं, करणीयं कार्यम् एतादृशाः विविधाः संस्कृतशिक्षणकार्यक्रमाः समाजे आयोजनीयाः इति। सायङ्कालसमये अथवा सप्ताहान्ते विरामदिनेषु एतादृशाः कार्यक्रमाः। एतद् आद्यं कर्तव्यम् अस्माकं संस्कृतज्ञानं। द्वितीयः मुख्यः कार्यक्रमः इत्युक्ते विद्यालयेषु महाविद्यालयेषु संस्कृतस्य इदानीं यादृशं पाठनं प्रचलत् अस्ति तस्य पाठनस्य पद्धतेः परिवर्तनम्। इदानीं छात्रसङ्ख्या ह्रियमाणा अस्ति चेत् किमर्थं ह्रियमाणा अस्ति? संस्कृतशिक्षणम् आकर्षकं नास्ति, तत्र छात्राणां रुचिः न भवति, केवलम् अङ्कप्राप्त्यर्थं ते पठन्ति इति वयं वदामः। अग्रे लाभः नास्ति इति कारणेन ते संस्कृतं न पठन्ति इति न, अङ्कप्राप्त्यर्थं संस्कृतं पठन्ति इत्यपि न। वस्तुतः संस्कृतं यदि रुचिकरं भवति, संस्कृतपठनं
संस्कृतपाठनं यदि रुचिकरं भवति, आकर्षकं भवति, तदा जनाः उत्साहेन, प्रेरणया, प्रेम्णा, इच्छया संस्कृतं पठन्ति। तर्हि संस्कृतशिक्षणे छात्रसंख्या अधिका करणीया चेत् एकः उत्तमः मार्गः इत्युक्ते संस्कृतपाठनम् आकर्षकं करोतु। तर्हि तत्र इदानीं नूतनप्रयोगाः करणीयाः। संस्कृतमाध्यमम् अधिकं कथम् आनेतुं शक्यते, संस्कृतपाठने संस्कृतं कथम् अधिकं कर्तुं शक्यते। इदानीं तु संस्कृतस्य विषये, रचनानां विषये, वाक्यानां विषये, व्याकरणविषये अधिकपाठनं भवति, अभ्यासाः न्यूनाः भवन्ति। वयं जानीमः तत्र का पद्धतिरस्ति, का समस्या अस्ति। संस्कृतशिक्षकैः अस्माभिः एतद्विषये अवश्यं ज्ञातव्यं, ज्ञायते अपि। हिंदी भाषा हिंदी माध्यमेन पाठ्यते, इंग्लिश माध्यमेन पाठ्यते, स्पेनिश माध्यमेन पाठ्यते, कन्नड माध्यमेन पाठ्यते, उत्कल माध्यमेन पाठ्यते। परन्तु संस्कृतम् अन्यभाषा माध्यमेन पाठ्यते। भवतु अन्यभाषा प्रयोगः भवतु, चिन्ता नास्ति। इंग्लिश पाठनसमये अपि मातृभाषायाः प्रयोगः भवति। परन्तु इंग्लिश भाषायाः परीक्षा लेखनम् इंग्लिश भाषया भवति अथवा मातृभाषा माध्यमेन भवति। इंग्लिश MA परीक्षा इंग्लिश माध्यमेन लिख्यते अथवा मातृभाषा माध्यमेन लिख्यते। इंग्लिश BA परीक्षा इंग्लिश माध्यमेन लिख्यते अथवा मातृभाषा माध्यमेन लिख्यते। किमर्थं संस्कृतेन न लिख्यते, अन्यभाषा माध्यमेन किमर्थं लिख्यते? अत एव किल संस्कृतस्य एतादृशी दुर्दशा आगता। अत एव किल संस्कृतविषये जनानाम् एतादृशं चिन्तनं। यदि संस्कृतविषये चिन्तनपरिवर्तनं, जनानां चिन्तनं परिवर्तनीयं, संस्कृतम् आकर्षकं करणीयं, तर्हि संस्कृतशिक्षणे परिवर्तनम् आनेतव्यम्। इदानीं तावत् 10-12 वर्षाणि यावत् संस्कृतपठनानन्तरमपि संस्कृते सः स्वस्य परिचयं वक्तुं न शक्नोति इति यदि स्थितिः अस्ति, भाषायाः प्रयोगं कर्तुं न शक्नोति, तर्हि तादृशशिक्षणेन किम्? यदि अस्माकमपि चिन्तनं तथैव अस्ति, भाषा मुख्यं न, भाषायां विद्यमानविचारः मुख्यः इति, तर्हि जनानां चिन्तने अस्माकं चिन्तने कः भेदः? जनाः अपि तदेव वदन्ति, भाषा नावश्यकं, तत्र ते विषयाः पर्याप्ताः, सर्वेषां ग्रन्थानाम् इदानीम् अनुवादः कृतः अस्ति, अतः पुनः संस्कृतं किमर्थं पठनीयम्? अनुवादं पठामः। जनाः यत् चिन्तयन्ति तदेव वयं संस्कृतज्ञाः अपि वदामः, यत् भाषा मुख्यं नास्ति, भाषायां विद्यमानं ज्ञानं मुख्यम्, अतः ज्ञानं शिक्षणीयं। तर्हि वयमपि भाषां त्यक्तवन्तः। यदि संस्कृतज्ञाः वयमेव संस्कृतभाषां त्यक्तवन्तः, पुनः समाजः त्यजति चेत् तत्र आश्चर्यं किमस्ति? समाजे इदानीं यदि तर्हि भाषापि आवश्यकी इति विचारः आनेतव्यः, तर्हि संस्कृतज्ञैः अस्माभिः प्रथमं सः विचारः स्वीकरणीयः, सः विचारः क्रियायाम् आनेतव्यः। बहुभिः कारणैः अद्य वस्तुतः संस्कृतविषये समाजे यः अभिप्रायः निर्मितः अस्ति, तत्र मूलं कारणं संस्कृतशिक्षणमस्ति। अस्माभिः संस्कृतशिक्षणे परिवर्तनम् आनेतव्यं। तत्र भाषायाः स्थानं भवेत्, विषयाणामपि स्थानमस्ति, ज्ञानस्यापि स्थानमस्ति। भाषाशिक्षणस्य लक्ष्यं ज्ञानशिक्षणमेव, वयमपि अङ्गीकुर्मः। तत्र भाषामाध्यमं, भाषा एव अन्तिमसाधनं न, परन्तु तद् माध्यमं विना ज्ञानं कथं दातुं शक्यते? तदर्थं तत् ज्ञानमपि प्रभावीरूपेण, परिणामकारिरूपेण दानाय अस्माभिः भाषाशिक्षणं करणीयं। संस्कृतप्रयोगसामर्थ्यं छात्राणां, शिक्षकाणां च वर्धनीयम्। एवं तदर्थं तर्हि संस्कृतशिक्षणे नूतनप्रयोगाः भवेयुः, संस्कृतशिक्षणम् आकर्षकं भवेत्, संस्कृतशिक्षणविधिपरिवर्तनं करणीयं, पद्धतिपरिवर्तनं करणीयं, पाठ्यपुस्तकानां परिवर्तनं करणीयं, परीक्षापद्धतिः परिवर्तनीया। एतत् सर्वं कर्तुं
विद्यमानसंस्कृतशिक्षकाणां प्रशिक्षणं करणीयम्। इदानीं ये संस्कृतशिक्षकाः सन्ति ते तु अनुवादपद्धत्या संस्कृतं पठितवन्तः, अन्यभाषामाध्यमेन संस्कृतं पठितवन्तः। भाषाविषये भाषाकौशलानां शिक्षणं तेषाम् अध्ययनकाले न आसीत्। अतः ते संस्कृतशिक्षकाः अपि इदानीं ये सन्ति लक्षशः जनाः, ते संस्कृतभाषायां प्रगल्भाः न सन्ति। संस्कृतभाषया ते अभिव्यक्तिं कर्तुं परिणामकारिरूपेण कर्तुं न शक्नुवन्ति। अतः प्रथमं तावत् संस्कृतशिक्षकाणां, वर्तमानसंस्कृतशिक्षकाणां संस्कृतेन अभिव्यञ्जनकौशलप्रशिक्षणं करणीयं। व्यापकरूपेण संस्कृतशिक्षकप्रशिक्षणं करणीयं। समाजस्य संस्कृतशिक्षणात् पूर्वं संस्कृतशिक्षकाणां संस्कृतपाठनं करणीयं, संस्कृतशिक्षणं करणीयं। भाषाकौशलानां संस्कृतेन भाषाकौशलानां तत्र पाठनं करणीयं, प्रशिक्षणं करणीयं। तर्हि एतदपि एकं महत् कार्यमस्ति। अस्मिन् कार्ये संस्कृतशिक्षकाणां, संस्कृतपण्डितानां, ज्ञानवतां, संस्कृतज्ञानवतां सर्वेषामपि अत्र अवधानं भवेत्। एवं तर्हि एतत् द्वितीयं कार्यं। प्रथमं कार्यम् आकर्षकपद्धत्या लोकानां सर्वत्र संस्कृतशिक्षणं, विविधसंस्कृतशिक्षणकार्यक्रमाः, संस्कृतपाठनकार्यक्रमाणां द्वारा जनजागरणं, जनाभिप्रायपरिवर्तनं, समाजे संस्कृतानुकूलवातावरणनिर्माणम् इत्यादि तत् प्रथमकार्यं। द्वितीयकार्यं यत् प्राथमिकस्तरतः विश्वविद्यालयस्तरपर्यन्तं भारते सर्वत्र संस्कृतशिक्षणे विधिपरिवर्तनं, पाठ्यक्रमपरिवर्तनं, पाठनपद्धतिपरिवर्तनं, परीक्षापद्धतिपरिवर्तनं, तदर्थं संस्कृतशिक्षकाणाम्, अध्यापकानां, प्राध्यापकानां प्रशिक्षणं। प्राथमिकस्तरतः विश्वविद्यालयस्तरपर्यन्तं सर्वेषां संस्कृत अध्यापकानां, प्राध्यापकानां प्रशिक्षणं चिन्तनीयं। तदर्थं प्रशिक्षणपाठ्यक्रमपरिवर्तनमपि करणीयं। तत् द्वितीयं कार्यं। तृतीयं कार्यम् अत्यन्तं महत्त्वपूर्णं, संस्कृतस्य अपि च आधुनिकविषयाणां च सम्बन्धकल्पनं। प्राचीनसंस्कृतवाङ्मये तदर्थं द्विविधं कार्यं करणीयं। प्रथमं कार्यं प्राचीनसंस्कृतवाङ्मये अद्यतन आधुनिकविविधविषयाणां सम्बन्धे ये विषयाः सन्ति, ये ग्रन्थाः सन्ति, तेषाम् आविष्कारः, अन्वेषणं, गवेषणं, तस्य प्रकाशनम् इत्यादि इत्यादि। पुनरपि वदामि, संस्कृतसाहित्ये, संस्कृतवाङ्मये, प्राचीनग्रन्थेषु, शास्त्रेषु, वेदादिषु अद्य आधुनिकज्ञानशाखाः याः सन्ति, रसायनशास्त्रम् इति वदतु, आङ्ग्लभाषायां यथा केमिस्ट्री, फिसिक्स्, सैकालजी अथवा एवं ये विषयाः सन्ति, एकोनामिक्स् भवेत्, सोशियल् स्टडीस् भवेत्, ये विषयाः सन्ति, तेषां विषयाणां सम्बन्धे संस्कृते यद्यदस्ति तस्य अन्वेषणं कृत्वा प्रकाशनं करणीयम् इति एकविधं कार्यं। द्वितीयविधं कार्यम् आधुनिकविषयाणां यानि पुस्तकानि सन्ति तेषां संस्कृतेन अनुवादः करणीयः। तदा द्विविधमपि कार्यं यदा भवति, इदानीं समस्या का, संस्कृतज्ञाः आधुनिकविषयान् न जानन्ति, आधुनिकविषयज्ञाः संस्कृतं न जानन्ति, द्वयोर्मध्ये अन्तरम् अस्ति। तदन्तरं पूरणीयं चेत् उभयता अपि कृतिनिर्माणं करणीयं। संस्कृतविषये, संस्कृतवाङ्मये ये आधुनिकविषयाः सन्ति तस्य आधुनिकभाषासु, तस्य नाम अन्यभाषासु प्रकाशनं करणीयम्। आधुनिकविषयाणां, संस्कृतग्रन्थेषु विद्यमानविषयाणाम् अन्यभारतीयभाषासु प्रकाशनं करणीयं। तथैव अन्यभारतीयभाषासु ये आधुनिकविषयाणां ग्रन्थाः सन्ति तेषां संस्कृतेन अनुवादः करणीयः। एवं
द्विमुखविचारप्रवाहस्य प्रारम्भः भवेत्, तदा तत्र कनेक्षन् इति यत् कथ्यते, सम्पर्कः सम्बन्धः स्थापितः भवति, तदा द्विमुखविचारप्रवाहः भवति, तेन संस्कृतम् अपि इतरैः अवगतं भवति, कृतं भवति। एवम् एतत् कार्यमपि करणीयं चेत् बहुविधं बहूनां शतशः सहस्रशः संस्कृतज्ञाः एतस्मिन् कार्ये आत्मानं योजयेयुः, तदा एव एतत् कार्यम्। इदानीं यानि त्रीणि कार्याणि मया उक्तानि, लोकानां संस्कृतपाठनं, संस्कृतशिक्षणे आकर्षकतायाः आनयनाय विविधप्रयासाः, संस्कृतशिक्षणे गुणात्मकपरिवर्तनं, गुणवत्तावर्धनम् इति द्वितीयं। तृतीयं विज्ञानार्थशास्त्रादिविषयेषु संस्कृतसम्बन्धकल्पनं, तैः विषयैः सह संस्कृतसम्बन्धकल्पनं, तत्र शोधकार्यम् इति। संस्कृत सैन्स् रिसर्च् इति यथा कथ्यते तथा तत्र आधुनिक टेक्नालजी अपि उपयोगः, आधुनिक टेक्नालजी संस्कृताय उपयोक्तव्यः, अपि च संस्कृतपाठनाय उपयोक्तव्यः इत्यादि इत्यादि। एतत् सर्वं तृतीयविधकार्याणि। एवं त्रिविधकार्याणि अस्माभिः आद्यतया चिन्तनीयानि इति भाति। सर्वसंस्कृतसम्बद्धसंस्थानानि, संस्कृतविश्वविद्यालयाः, संस्कृतप्राध्यापकाः, संस्कृतविभागाः, भिन्नभिन्नसंस्कृतसम्बद्धसंस्थाः, शैक्षिकसंस्थाः, ये सर्वे अपि यदि एतेषु त्रिषु कार्येषु कार्यक्रमान् स्वीकुर्वन्ति, तर्हि अस्माकं सर्वेषां प्रयत्नः एकमुखीभूतः सन् फलदः भवेत्। वयं जानीमः, यदा सूर्यकिरणानि सर्वाणि एकमुखानि भूत्वा एकत्र केन्द्रितानि भवन्ति, तदा तत्र अग्नि उत्पत्तिः भवति। तथा तदेव फोकस्ड् कार्यम् अस्माभिः सर्वैः अपि एवम् एकमुखाभिमुखं भूत्वा अस्माभिः कार्यं करणीयं, सम्भूय कार्यं करणीयं। तत्र सम्भूय सर्वेषां शक्तिः संयोज्य कार्यकरणम् इत्युक्ते एवम् आद्यतानां निश्चयं कृत्वा तदनुगुणं तत्र प्रथमं द्वितीयं तृतीयम् इति एवम् एतानि त्रीणि कार्याणि आद्यतासूच्यां प्रथमम् आयान्ति इति मे भाति। एतेन संस्कृतक्षेत्रे अपि परिवर्तनम् आगच्छति, समाजे अपि परिवर्तनम् आगमिष्यति। तथा अस्माभिः एतद्विषये पुनश्चिन्तनं करणीयम्। एतानि त्रीणि कार्याणि अत्यन्तमहत्त्वभूतानि, तेषां विषये वयं सर्वे अपि अवश्यं चिन्तयामः।